శ్రీయాన్స్ పేట ఇది సాంబ్రాణి పొగేయటం అంటే ఒళ్ళంతా ఈ వేడి ఎక్కడ తగులుతుంది అసలు వేడి లేదు అంతే ఉంటుంది అది వాటికి ఇక చాలు పొగ చూపించడం సాంబ్రాణి పొగ అంటే అది అది ఉంటే ఉండదు వాడికి జాగ్రత్త అండి మీకు అంటుతుంది అది ఇది లేదు అయిపోయింది తలదూకుంటావా పసుపు తాడు ఎక్కడ పెట్టా ఇక్కడ పెట్టా పసుపు కలిపి ఓహో శ్రీయాన్స్ నువ్వు మంచి దూకుంటున్నావారా దూకో దూకో శ్రీయాన్స్ బేటా దూకో ఓకే ఓకే దా అనంతాయ నమః గోవిందాయ నమః గోవిందాయ నమః You changed Janivaram or you have Janivaram? No, I don't have. You want to write it, right? Yeah. देवी गायत्री चंदः देवी गायत्री चंदः परब्रह्म परब्रह्म परमात्मा देवता परमात्मा देवता प्राणायामे प्राणायामे विनियोगः विनियोगः ओम भूः ओम भूः ओम भुवः ओम भुवः ओगुं सुवः ओम ओगुं सुवः ओगुं सः ओम महः ओम महः ओम महः ओम जनः ओम जनः ओम तपः ओम तपः ओम सत्यम् ओम सत्यम् ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम आपः ओम आपः ज्योतिरसः ज्योतिरसः अमृतम् अमृतम् ब्रह्मा ब्रह्मा भूर्भुवस्सुवः भूर्भुवस्वः ओम ओम मम मम उपात्ता उपात्ता समस्त समस्त दुरिता दुरिता क्षयद्वारा क्षयद्वारा श्री परमेश्वर श्री परमेश्वर प्रीत्यर्थं प्रीत्यर्थं मम मम श्रौता श्रौता स्मार्ता स्मार्ता विहिता विहिता नित्यकर्म नित्यकर्म अनुष्ठान अनुष्ठान योग्यता योग्यता सिद्ध्यर्थं सिद्ध्यर्थं ब्रह्मतेजः ब्रह्मतेजः अभिवृद्धिः अभिवृद्धिः अर्थं अर्थं मम मम कुमार कुमार जनन जनन अंगतया अंगतया एकादश एकादश दिन दिन अनन्तरे अनन्तरे उपवीता उपवीता धारणम् अहं करिष्ये Put it in water and leave it. यज्ञोपवीता यज्ञोपवीता पूजा करिष्ये करिष्ये उपवीते उपवीते ब्रह्माणं ब्रह्माणं ध्यायामि आवाहयामि आवाहयामि महाविष्णुं ध्यायामि आवाहयामि आवाहयामि परमेश्वरं ध्यायामि आवाहयामि यज्ञोपवीता देवताभ्यः नमः रत्नसिंहासनं समर्पयामि स्वागतं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं करिष्ये ओमापोष्टामयो भुवस्तान ऊर्जे ददातना महेरणाय चक्षसे यो वश्वतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथा आपो जनयथाचनः आचमनीयं समर्पयामि दिव्य परिमल गंधान धारयामि परिद्र कुंकुमचूर्णं समर्पयामि अक्षता समर्पयामि नामपूजा करिष्ये ब्रह्मणे नमः महाविष्णवे नमः श्री परमेश्वराय नमः यज्ञोपवीत देवताभ्यः नमः
नमः समस्त उपचारान् समर्पयामि First touch to bhumi. Okay. स्योना पृथिवी सोनापतिः भवा भवा अनुक्षरा अनुक्षरा निवेशनी निवेशनी यच्चानः यच्चानः शर्मा शर्मा सप्रथाः सप्रताः उदुत्यं उदित्यं जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यं right hand up. Okay. ओम यज्ञोपवीतं परमं पवित्रं प्रजापतेः यत् सहजं पुरस्तात् आयुष्यम् अग्र्यं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः ओम ममा अनंताय नमः गोविंदाय नमः मम गृहस्थाश्रम अंगतया द्वितीय यज्ञोपवीत धारणं अहं करिष्ये this one you don't need to yes Oh. you can see यज्ञोपवीतं परमं पवित्रं प्रजापतेः यत् सहजं पुरस्तात् आयुष्यम् अग्र्यं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः like this yeah ओम अच्युताय नमः अनंताय नमः गोविंदाय नमः वाशी पेट 4 गायत्री